ओम श्री गणेशाय नमः। हरि ओम। मा छन्दः प्रमा छन्दः प्रतिमा छन्दौ अस्त्रिवय छन्दः पंक्ति छन्द अष्टिक छन्दौ बृहत् छन्दौ निष्टुप छन्दौ विराट छन्दौ गायत्री छन्दस्तृष्टुप छन्दौ जगत् छन्दः पृथ्वी छन्दोऽन्तरिक्षं छन्दो द्यौश्छन्दः समास छन्दो नक्षत्राणि छन्दो वाक्छन्दो मनश्छन्दः खगच्छन्दो हिरण्यं छन्दो गौच्छन्दो जाच्छन्दो स्वच्छन्दः प्राणाय स्वाहा पानाय स्वाहा ध्यानाय स्वाहा। अम्बे अम्बिकें बालिकै नमः नयति कश्चन स सत्यसकः सुभद्रिका काम्पीलवासिनीम्। ॐ गणानान्त्वा गणपतिं हवामहे प्रियाणान्त्वा प्रियपतिं हवामहे निधीनान्त्वा निधिपतिं हवामहे वसौ मम अहमजानि गर्भधम त्वमजासि गर्भधम्। गायत्री त्रिष्टुप जगत्य नष्टुप पंक्त्या सह बृहत्युष्णिहा ककुप्सुचिभिः संयन्तत्वा द्विपदायाश्च चतुष्पदास्त्रिपदायाश्च खट्पदाः विछन्दायाश्च सछन्दाः सूचेभिः संयन्तत्वा सहस्तोमाः सह छन्दः आवृतः सह प्रमा ऋखयः सप्तदैव्याः पूर्वे खां पन्था मनुदृश्य धीरा अन्नवालिभिरैरथ्यो नरस्मिन्। ॐ जजाग्रतौ दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्मण्यपसौ मनिः किणो जग्निः कृण्वन्ति विदधे क्षुधिराः यत् पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तुं। यत्प्रज्ञानमुत्तचेतो धृतिश्च ज्योतिरन्तरं रतं प्रजासु यस्मान्निते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परिगृहीतमृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामजौ कुक्षिजस्मिन् प्रतिष्ठिता रत्ना भाविवाराः यस्मिन् सिचित्तघं सर्वमौतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुकारथिरस्वानिव जन्मनुख्याने नीयतेभिः सुभिर्वाजिन इव हत्प्रतिष्ठन् जदजिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ। सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिगं सर्वतः स्पर्त्वा तिष्ठदशाङ्गुलम्। पुरुष एवेदघुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानुजदन्नेनातिरोहति एतावानस्य महिमा तोज्यायाश्च पुरुषः पदोष विश्वा भूतानि त्रिपादस्यामृतं देवी त्रिपादूर्ध्व उदैत् पुरुषः पदोष्येह भवत् पुनः ततो विक्वं यत्र मत्सनसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिचत पश्चात् भूमिमथो पुरः तस्मादज्ञात् सर्वहुतः संव्रतं
प्रखदाजम् प्रसूस्ताश्चक्रे वायव्या नारण्याग्राम्याश्च जै तस्मादग्न्या सर्वहुत्तरि च सामा निजग्निरे छन्दा घोषे जग्निरे तस्माद्यजु तस्मादजायत तस्मादस्वा अजायन्त जैकेचो भयादतः गावो जग्निरे तस्माज्जात अजावयः तञ्जग्नं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे यत्पुरुखं व्यददुः कतिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते मुखमासि बाहुराजन्यः क्रतः ऊरु तदस्य जग्वैश्यः पत्यां दुशूद्रो अजायत चन्द्रमा मनसौ जातश्चक्षुः सूर्यो अजायत क्षोत्राद्वायुश्चक्रा न च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोजोः समवर्तत पद्भ्यां भूमिर्दिशः क्षोत्रात् लोकान् यत्पुरुखेण हविखा देवा जज्ञमतन्वत वसन्तो स्यासीताजन्वेक्म इत्मः शरदवि सप्तास्यासनपरिधयस्त्रीः सप्तमिदः कृताः देवा जज्ञन् अन्नवान अवत्नन् पुरुखं पशुं मा जग्नेन जग्नमयजन्त देवास्त निधर्माणि प्रथमन्यासन्न स्तेहनागं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः अद्यः संव्रतः पृथ्व्यैरसा च विश्वकर्मणः समवर्त ताग्रे तस्य त्वष्टा विदधरूपमेति तन्वतश्च देवत्वमाजानमग्रे द्वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तु भुवनानि विश्वा यो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मणे रुचं रामं जनयन्तो देवा अग्रे तदब्रुवन् जत्वेवं रामणो विद्या तस्य देवा असन्वसे पृच्छते लक्ष्मीश्च पत्न्या वहोरात्रे वासवे नक्षत्राणि रूपमस्ति नो व्यासम् इष्णन्निखाणमुम्म इखाण सर्वलोकम् इखाण हरिः ॐ आसु शेषानौ वृषभो न भीमौ घनागनः क्षोभणश्चरखणीनां संक्रन्दनौ निमिष एकवीरः सप्तगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेन निमिषेण जित्ना दुत्तारेण दुश्चवनेन कृष्णना तदिन्द्रेण जयत तसदयुधो नर इकुहस्तेन वृष्णा स इकुहस्तैः सनिखङ्गिभिर्वशी सगो सृष्टा स युध इन्द्रौ गणेन सगो सृष्टिसोमप बाहुशतयुक्रधनवापतिः ताभिरस्ता बृहस्पते परिदीयारतेन रक्षोः मित्रा अपबाधमानः प्रभनञ्जन्त सेनाः प्रमणो जुदा जयन समाक्रमे द्वयवितारथानां बलविज्ञाय स्थविरः कवीरः सर्वान्व
वाजी सहमान उग्रह अभिवीरो अभिसत्वासहोजा जयत्रमिन्द्र रथमातिष्ठ गोवित गोत्र वेदंगो विद्वं वज्रबाहुञ्जयन्तमच्म प्रमणन्तमोजसा इमगुं सजाता अनुवीर्यथमिन्द्रगुं सखायो अनुसघूरवद्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुच्छवनः पतनः खाडयुद्योष्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसन्नेता बृहस्पतिर्दक्षिणा जग्नः पुरः एतु सोमः देवसेनानाम् अभिवञ्जतेनाम् जयन्तेनां मरुतो जन्वग्रह्म इन्द्रस्य वर्णौ वरुणस्य राज्ञ आदित्यानां मरुता दुसर्द उग्रह्म महामनसां भुवनच्चवानां घोघो देवानां जयता मुदस्तात् ऊर्ध्वखयमघवन्नायुधान्युत्सत्त्वकानामामकानां मनागुषि ऊर्ध्वहतन्हन्वाजिनान् वाजिनान् युत्रथानां जयतां जन्तु गोखाः अस्माकमिन्द्रः सम्प्रतेको दजैकस्माकञ्जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेवा अवताः वेको आमेखाञ्चित्तं प्रतिलोभयन्ति ग्रहाणान्य अपरेः अभिप्रेः निद्रासु शोके रन्धेनामित्रा तमसा सचन्ताम अवसृष्टा परापतसरत्वे ब्रह्मसगुंसिते गच्छामित्रा प्रपद्य स्वमामिखान् कञ्चनौचिखः प्रेता जयत नर इन्द्रो वः सरिमजच्छतु उग्रावः सन्तु बाहवो न दृश्याय जत सत असौजा सेना मरुतः अरेखामभेतित ओजसा पदमानाताङ्गो तमसा प्रवर्तेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मजच्छतु विश्वाः शर्मजच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्वानुदेवा मदन्तु हरिः ॐ बिभ्राट् प्रहतिवतु सौम्यं मद्वायुरदग्नवतावविहुतं वातजूतोजो अभिरक्षतिक्मना प्रजाः पुपूखपुरुधा विराजति उदुत्यञ्जातवेदसन्देवं वहन्ति केतवा दृशे विश्वाय सूर्यं धेनापवकचक्षुषा भूरण्यन्तञ्जना अनु त्ववरुण पश्यसि देव्या वर्भजों आगतगुरतेन सूर्यत्वचा मध्वायज्ञगो समञ्जाते तं प्रतनथायं भेनश्चित्रं देवानां तं प्रकनता पूर्वता विश्वते मता ज्येष्ठतातिं बरहि कत्वस्वर्वेदम् प्रतीचीनन् व्रजनन्नदोहसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत् प्रश्निगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुसङ्गमे सूर्यशशि सुन विप्रामतिविरिहन्ते चित्रं देवानामुद्गादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः अप्राध्या वा पृथ्वी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तु खच आन इडा भिर्विदथे सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानु मत्सतानो विश्वं जगदभिपित्वे मनीका यतद्यकच व्रत्रहन्नुदगा अभिसूर्य सर्वन्त्रदिन्द्रते वसे तरणिर्विश्वदशतो ज्योतिषक्रदसि सूर्य विश्वमा
भासिरोचनं तत्सूर्यस्य देवत्वन्महित्वं दद्याकर्तूरविततगुसंजभार जदेदयुक्तहरितः सदस्थादाद्रात्रिवासस्तु नुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते ध्योरूपस्ते अनन्तमन्यदृषदस्य पाजः कृष्णमन्यध्वरितः सम्भरन्ति वन्महा असि सूर्यबडादित्यमहा असि महस्ते सतो महिमा पनसते वादेव महा असि वत्सूर्यस्य वसा महा असि सत्रादेव महा असि मनः देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यं स्वाहयन्त इव सूर्य विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्न दिदिम् अद्यः देवा उदिता सूर्यस्य निरहसः पिप्रता निरवध्यात् तन्नो मित्रो वरुणो मामहन्तमामदिति सिन्धुः पृथिवी उत द्योः आकृष्टेन रजसा वर्तमानो निवेशयन्न व्रतं व्रतञ्च हिरण्येन सविता रथेन देवो याति भुवनानि पशयन् हरिः ॐ मा ॐ भूर् भुव ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया न स्तनवासन्तमया गिरिसन्ता विचाकसे यामिकं गिरिसन्त हस्ते बिभरक्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गंसैः पुरुखं जगत शिवेन वचसा त्वा गिरिशा च वदामसे जधानः सर्वमि जगदयक्ष्मगं सुमना असत अध्यवौ च दिवता प्रथमो दैव्यौ विकक अहिंच सर्वाण्यं भयन्त सर्वांच धातु धान्यो धराचेः पराशुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः यचैन रुद्रा अभितो दिक्षु श्रिताः सहस्रसो वैखागुंहेड इमहे असौजो वसर्पतिनीर्अग्रीवो विलोहितः उतैनन् भूपा अदृशन् नुदहार्यः सतृष्टो मृडयाति नः नमोऽस्तु अग्रीवाय सहस्राक्षाय मे दुःखे अथो जै अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुपयो राज्ञोर्याम याचते यतैकवः परत भगवो अविजयन्दनुः कपर्दिनो विसल्लयो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निका गदेः जातेः तिरमीढुस्तमस्ते बभूवते धनुः अयात्मान् विश्वतस्त्वमयक्षमया परिभुज परिते धनवनो हे कीर्त्मान् वर्णतु विश्वतः अतो ज इत्भुदिस्तवारे अस्मन्निदेहितम् अवतत्य धनुष्टगुंसत्राक्षसते कुदे निषेज शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय दृष्टवो भाव्यामुतते नमो बाहुभ्यान्तवधन्वने मानौ महान्तमुतमानो अर्भकं मान उक्षन्तमुत्तमान उक्षितं मानु वदेः पितरं होतमातरं मान प्रियास्तनयो रुद्ररि ऋकः मानस्थौ केतनये मान आयुखिमानो भूकुमानो अश्वेखुरि ऋकः मानो वीरान् रुद्रभामिनो वधीर्हविक्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये
नमो नमः सक्वेञ्जराय त्विकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुसाय व्याधिनिन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमो रोहिता यतपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्त्रतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उचैर्गोखाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्वनां पतये नमो नमः सहमानाय नित्याधीन अव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुपायस्ते नानां पतये नमो नमो निचैरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इकुदिमते तस्कराणां पतये नमो नमः स्रकायभ्यो जिगागुसद्भ्यो मुष्णतं पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरदभ्यो विक्रान्तानां पतये नमो नमः उष्णीकिणे गिरिचराय कुलञ्चानं पतये नमो नमः इकुमद्भ्यो धनवाय विच्छवो नमो नमः आतन्वानेभ्यः प्रतिददाने विच्छवो नमो नमः आयच्छद्भ्यो शतविच्छवो नमो नमो विश्रद्भ्यो विद्यविच्छवो नमो नमः स्वपद्भ्यो जाग्रद्विच्छवो नमो नमः शयानेभ्यः आसीने विच्छवो नमो नमः तिष्ठद्भ्यो धावतिच्छवो नमो नमः सभाभ्यः सभापतिविच्छवो नमो नमो स्वेभ्यो स्वपतिविच्छवो नमो नमः आव्यादिनीभ्यो विविद्यन्ते विच्छवो नमो नमः गणादित्रगौहति विच्छवो नमो नमो गणेभ्यो गणपतिविच्छवो नमो नमो भ्रातेभ्यो भ्रातपतिविच्छवो नमो नमो रथेभ्यो रथपतिविच्छवो नमो नमो विरूपेभ्यो विश्वरूपे विच्छवो नमो नमः सेनाभ्यः सेनानि विच्छवो नमो नमो रथिभ्यो अरथे विच्छवो नमो नमः क्षत्रभ्यः संग्रहीत्रविच्छवो नमो नमः महद्भ्यो अर्भके विच्छवो नमः नमस्तक्षभ्यो रथकारे विच्छवो नमो नमः कुलालेभ्यः कर्मारे विच्छवो नमो नमो निखादेभ्यः पुञ्जिष्ठे विच्छवो नमो नमः स्वनिभ्यो भृगयो विच्छवो नमो नमः स्वभ्यः स्वपति विच्छवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधनवने च नमो गिरिशयाय च शक्तिविष्टाय च नमो मेरुस्तमाय चैकुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्खीयसे च नमो वृधाय च सप्रते च नमो व्याय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगलभाय च नमो जघन्याय च पुत्न्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय
च वसन्या च नम पूर्वजाय च खल्याय च नमो वन्याय च कक्षाय च नम स्रवाय च प्रतिसर्वाय च नम आसुखेनाय च सुरथाय च नमः शूराय च ववेदिने च नमो बिल्मिने च कवचिने च नमो हरिमिणे च वरूधिने च नमः श्रुताय च श्रुतसेन च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च क्रमसाय च नमो निखङ्गिणे चैकुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधा यच सुधनवने च नमः सुक्ताय च पत्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो वीव्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो द्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय ॐ नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः आर्जाय च वार्जाय च नमः तर्णाय च तर्णाय च नमस्तीर्याय च कुल्याय च नमः शक्याय च प्रेण्याय च नमः सिकत्याय च प्रवायाय च नमः केगंशिलाय च क्षैणाय च नमः कप्रदिने च पुलस्तायै च नमः हिरण्याय च प्रपथ्याय च नमो व्रजाय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेक्याय च नमः काट्याय च गपरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुसव्याय च रजस्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमः दुर्माणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृत्यो दानुकृतश्चवो नमो नमो वाकिरिकेभ्यो देवानागुहृतेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणकेभ्यो नमः अनिहतेभ्यः द्रापे अंधसस्पते दरिद्रनीललोहिता आसां प्रजानामेकां पशूनां माभिर्मारुमोचनः किञ्चन ममत इमा रुद्राय तवसे कपर्दिने शयद्वीराय प्रपरामहे मतिः यत समसति पदे चतुपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा विश्वा बेकजे शिवा ऋतस्य बेकजे तया नो मृडजीवसे परिनो रुद्रसहे त्रिवेणक्तु परिपेखस्य दुर्मतिर्घायोः अवस्थिरामघवद्यस्तनुपमीड्वस्तौ काय तन्नयाय मृडमीड्स्तमशिवतमसि वो नः सुमना भव परमे दक्ष आयुधन्निधाय प्रतिम्बसान आचर पिनाकं विप्रदागहि विकीर्द्रविलोहित नमस्ते अस्तु भगवा जास्ते सहस्रगुं हेतयो नमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहवो तव हेतयः तासामीशानु भगवः पराचैना मुखाकृधीय संज्ञाता सहस्राणि जैरुद्रा अधिभूम्यां तेखागं सहस्रयोजने वदनवाहनि तन्मसि अस्मिन् महतर्णवेन्तरिक्षे भवा अधि तेखागं सहस्रयोजने वदनवाहनि तन्मसि नीलग्रीवाः सितिगण्डादिवगो रुद्रा उपसिताः तेखागं सहस्रयोजने वदनवानि तन्मसि नीलग्रीवाः सितिगण्डाः सर्वादक्षमाचरा
ते कागं सत्रयोजने वदनवानि तन्मसि जैवृक्षै कुशपिञ्जरा नीलग्रीवा विलोहिताः ते कागं सत्रयोजने वदनवानि तन्मसि जयभूतानामधिपतयो विशिकासः कप्रदिना ते कागं सत्रयोजने वदनवानि तन्मसि जयपथं रक्षय ऐलव्रदा आयुर्जुदः ते कागं सत्रयोजने वदनवानि तन्मसि जयतीर्थानि प्रचरन्ति सृकाहस्तानि कङ्गिणः ते कागं सत्रयोजने वदनवानि तन्मसि जन्ये कुविद्यन्ति पात्रे कुपिबतौ जनान् ते कागं सत्रयोजने वदनवानि तन्मसि जयतावन्तश्च भूयागु सचरिषो रुद्रावितस्थिरे ते कागं सत्रयोजने वदनवानि तन्मसि नमोऽस्तु रुद्रेभ्यो जय देवि जय काम्बरिकमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वा तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जनदिक्मौ जश्चनो द्वेष्टितमे खाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जयखां वातैकवः तेभ्यो दश प्राचीर दश दक्षिण दश प्रतीचि दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जनदिक्मौ जश्चनो द्वेष्टितमे खाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जय पृथियं जय खामन्नमेकवः तेभ्यो दश प्राचीर दश दक्षिण दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जनदिक्मौ जश्चनो द्वेष्टितमे खाञ्जम्भे दद्मः हरिः ॐ ॐ भूर्भुवः स्वः नमस्ते रुद्रमन्यवौतो ते कवे नमः व्यामुदते नमः जाते रुद्रशिवा तनूरघोरापापकाशने तया न स्तनवासन्तमया गिरिसन्ता विचाकसीः यामिकं गिरिसन्तस्ते विवर्क्षस्तवे शिवं गिरित्रधं गुरुमाहि पुंसेः पुरुखां जगता शिवेन वचसा त्वा गिरिसा छावदामसि जटा न सर्वं जगत यक्ष्मकं सुमना असतध्यवौ च दधिवक्ता प्रथमौ दैव्यौ विककायञ्च सर्वाण्यं भयन्त सर्वांश्च जातु धान्यौ धराचीः पराशुव असौजस्ताम्रौ वरुणौ तभ्रौ सुमङ्गल जैन गौरद्रावितौ दिशुषिताः सहस्रशो वैखागुहेड ईमहे असौजौ वसपति नीलग्रीवौ विलोहितः उतैनन् गोपा अदृशन् नुदहार्यः सदृष्टौ मृडयाति नः नमोऽस्तु अग्रीवाय सहस्राक्षाय मे दुःखे अथो जय अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुपयो राज्ञोर्याम याचते यतैकवः परत भगवो अविजयन्दनुः कपर्दिनो विसल्लयो बाणवा उत अनेसन्नस्य जाइकव अभुरस्य निकम् गदेः जातेः तिरमीढुस्तमस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्षमया परिभुज परिते धनवनो हे कीर्त्मान् वृणक्तु विश्वतः अतो ज इभुदिस्तवारे अस्मन्निदेहितम् अवतत्य धनुष्टगुंसत्राक्षसते कुदे निषेज शल्यानां मुखा शिवौ नः सुमना भव नमस्त आयुधाय नातताय दृष्टवो भाव्यामुतते नमो बाहुभ्यान्तवधन्वने मानौ महान्तमुतमानु अर्भकं मान उक्षन्तमुतमान उक्षितं मानु वदेहि पितरं होतमातरं मान प्रियास्तनयो रुद्ररि ऋकमानस्तौ केतनयमान आयुखिमानो भूकुमानो अस्वेकुरि ऋकमानो वीरान् रुद्रभामिनो वधीरः विक्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये
नमो नमः सक्पिञ्जराय त्रिकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुसाय व्याधिनिन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमो रोहिता यतपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्त्रतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उचैर्गोखाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्मनां पतये नमो नमः सहमानाय निव्याधिन अव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुपायस्ते नानां पतये नमो नमो निचैरवै परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इकुदिमते तस्कराणां पतये नमो नमः स्रकायभ्यो निगागुसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विक्रान्तानां पतये नमो नमः उष्णीकिणे गिरिचराय कुलञ्चानां पतये नमो नमः इकुमद्भ्यो धनवायिभ्यश्चवो नमो नमः आतन्वानेभ्यः प्रतिददाने बिच्छवो नमो नमः आयच्छद्भ्यो सद्भ्यश्चवो नमो नमो विश्रद्भ्यो विद्भ्यश्चवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्चवो नमो नमः शयानेभ्यः आसीनेभ्यश्चवो नमो नमः तिष्ठद्भ्यो धावतिश्चवो नमो नमः सभाभ्यः सभापतिभ्यश्चवो नमो नमो स्वेभ्यो स्वपतिभ्यश्चवो नमो नमः आव्यादिनीभ्यो विविद्यन्तेभ्यश्चवो नमो नमः उगणादत्रगौहतिभ्यश्चवो नमो नमो गणेभ्यो गणपतिभ्यश्चवो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्चवो नमो नमो रथेभ्यो रथपतिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः सेनाभ्यः सेनानिभ्यश्चवो नमो नमो रथिभ्यो अरथेभ्यश्चवो नमो नमः क्षत्रभ्यः संग्रहीतृभ्यश्चवो नमो नमः महद्भ्यो अर्भकेभ्यश्चवो नमः नमस्तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्चवो नमो नमः स्वनिभ्यो भृगयोभ्यश्चवो नमो नमः स्वभ्यः स्वपतिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधनवने च नमो गिरिशयाय च सिद्धिविष्टाय च नमो मेढुस्तमाय चैकुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्खीयसे च नमो वृधाय च सप्रते च नमो व्याय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगलभाय च नमो जगन्याय च पुत्न्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय
च वसन्या च नम पूर्वजाय च खल्याय च नमो वन्याय च कक्षाय च नम स्रवाय च प्रतिसर्वाय च नम आसुखेनाय च सुरथाय च नमः शूराय च ववेदिने च नमो बिल्मिने च कवचिने च नमो हरिमिणे च वरूधिने च नमः श्रुताय च श्रुतसेन च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च क्रमसाय च नमो निखङ्गिणे चैकुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधा यच सुधनवने च नमः सुक्ताय च पत्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो वीप्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रीवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय ॐ नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः आर्जाय च वार्जाय च नमः अतर्णाय च तरणाय च नमस्तीर्याय च कुल्याय च नमः शक्याय च प्रेण्याय च नमः सिकत्याय च प्रवायाय च नमः केगंशिलाय च क्षैणाय च नमः कप्रदिने च पुलस्तायै च नमः हिरण्याय च प्रपथ्याय च नमो व्रजाय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेक्याय च नमः काट्याय च गपरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुसव्याय च रजस्याय च नमो लोप्याय चौलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमः दुर्माणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृत्यो दानुकृतश्च वौ नमो नमो वाकिरिकेभ्यो देवानागुहृतेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणकेभ्यो नमः अनिहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहिता आसां प्रजानामेकां पशूनां माभिर्मारुन्मोचनः किञ्चना ममत इमा रुद्राय तवसे कपर्दिने शयद्वीराय प्रपरामहे मतिः यत समसति पदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा विश्वा बेकजे शिवा ऋतस्य बेकजे तया नो मृडजीवसे परिनो रुद्रसहे त्रिवेणिक्तु परिपेखस्य दुर्मतिर्घायोः अवस्थिरामघवत्यस्तनुपमीड्वस्तौ काय तन्नयाय मृडमीड्स्तमशिवतमसि वो नः सुमना भव परमे वृक्ष आयुधन्निधाय प्रतिं वसान आचर पिनाकं विप्रदागहि विकीर्द्रविलोहित नमस्ते अस्तु भगव जास्ते सहस्रगुं हेतयो नमस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहवो तव हेतयः तासामीशानु भगवः पराचेना मुखाकृधीय संज्ञाता सहस्राणि जैरुद्रा अधिभूम्यां तेखागं सहस्रयोजने वदनवाहनि तन्मसि अस्मिन् महतर्णवेन्तरिक्षे भवा अधि तेखागं सहस्रयोजने वदनवानि तन्मसि नीलग्रीवाः सितिगण्डादिभगो रुद्रा उपसिताः तेखागं सहस्रयोजने वदनवानि तन्मसि नीलग्रीवाः सितिगण्डाः सर्वादक्षमाचर
पराः ते कागुंसत्रयो जनैव धनवानि तन्मसि जैवृक्षै कुशपिञ्जरा नीलग्रीवा विलोहिताः ते कागुंसत्रयो जनैव धनवानि तन्मसि जयभूतानामधिपतयो विशिकासः कप्रदिना ते कागुंसत्रयो जनैव धनवानि तन्मसि जयपथम्पति रक्षय ऐलव्रता आयुर्जुदः ते कागुंसत्रयो जने वदनवानि तन्मसि जयतीर्थानि प्रचरन्ति सृकाहस्तानि कङ्गिणः ते कागुंसत्रयो जनैव धनवानि तन्मसि जयन्नेकुविद्यान्ति पात्रैकु पिबतौ जनान् ते कागुंसत्रयो जनैव धनवानि तन्मसि जयतावन्तश्च भूयागु सचरिषो रुद्रावितस्थिरे ते कागुंसत्रयो जनेव धनवानि तन्मसि नमोऽस्तु रुद्रेभ्यो जय देवि जय काम्बरिकमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशो द्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जनदिक्मौ जश्चनो द्वेष्टितमे खाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जय काम्वातैकवः तेभ्यो दश प्राचीर दश दक्षिण दश प्रतीचि दशोदीचिर्दशोर्द्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जनदिक्मौ जश्चनो द्वेष्टितमे खाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जय पृथियं जय खामन्नमिकवः तेभ्यो दश प्राचीर दश दक्षिण दश प्रतीचिर्दशोदीचिर्दशोर्द्वाः तेभ्यो नमो अस्तु ते नो वान्तु ते नो मृडयन्तु ते जन्दिक्मौ जश्चनो द्वेष्टितमे खाञ्जम्भे दद्मः हरिः ॐ ॐ भूर्भुवं स्वः नमस्ते रुद्रमन्यवौतो ते कवे नमः वाव्यामुदते नमः जाते रुद्रशिवा तनूरघोरापापकाशने तया न स्तनवासन्तमया गिरिसन्ता विचाकसीः यामिखं गिरिसन्तस्ते विवर्क्यस्तवे शिवं गिरित्रधं गुरुमाहि पुंसेः पुरुखं जगता शिवेन वचसात्वा गिरिसा छावदामसि यथा न सर्वं जगत यक्ष्मकं स्वमना असत ध्रुवौ च दधिवक्ता वृतमौ दैव्यौ विककायञ्च सर्वाण्यं भयन्त सर्वाञ्च जातु धान्यौ धराचीः परासुव असौजस्ताम्रौ वरुणौ तभ्रौ सुमङ्गल जैन गौरद्रावितौ दिशुषिताः सहस्रशो वैखागुहेड ईमहे असौजौ वसपति नीलग्रीवौ विलोहितः उतैनन् गोपा अदृशन्नदृशन्नुदहार्यः सदृष्टौ मृडयाति न नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मे दुःखे यतो जेयस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमञ्च धन्वनस्तमुभयो राज्ञो जामं याश्च ते हतैकवः पराता भगवौ अपविजन्ननु कप्रदिनो विशल्यो बाणवा उत अनेसन्नस्य जायिकव आगुरस्य निगङ्गदे जाते हेतिर्मेडुस्तमास्ते बभूवते धनुतयास्मान् विश्वतस्तमयक्षमया परिभुज परिते धनवनौ हेतिर्स्मान् मृणतु विश्वतः अतो जयकुतिस्तवारे अस्मन्निदेहितम् अवतत्यधनुष्टगुं सक्राक्षसते कुदै निषेच्य शल्यानां मुखा शिवो नः सुमना भवनमस्तायुधाय नात्तताय कृष्णवै भाभ्यामुत्तते नमो बाहुभ्यन्तव धनवने मानो महन्तमुत्तमानो अर्भकं मानक्षन्तमुत्तमान उक्षितं मानो वधीः पितरं मोत्तमातरम् मानः प्रियास्तनवो रुद्ररीरिकः मानस्तौ केतनये मान आयुकिमानो गोकुमानो अश्वेकुरीरिकः मानो वीरान् रुद्रभामिनौ वधिरः विक्मन्तः सदमित्वा हवामहे एकते रुद्रभागः सस्तम्भिकया तञ्जुखश्रुत्वा हैकते रुद्रभाग आकुष्टे पशुः अवरुत्रिमदीमयवदेवं त्र्यम्बकम् जथानु वस्य संस्कर्यदतानः श्रेयसंस्कर्यदथानु व्यवसाययात् नमस्ते रुद्रमन्यवहुतो तैखवै नमः बाहुभ्यामुत्तते नमः जाते रुद्रशिवातनूरघोरापापकाशिनि तया नस्तनवासन्तमया गिरिसन्ता विचाकसेः न तं विदाथय इमा जना नान्यदुक्माकमरन्त बभूव निहारेण प्रावता जलप्याचा सुप्रपौक्तसा चरन्ति विश्वकर्माय जनिष्ठदेव आदिर्गन्धर्वो अभवद्वितीयः तृतीयः पिता जनितौ खदी नाम पार्थङ्गपदतात पुरुत्रा मेढ समदेवतम शिवो न समना भव
परमे वृक्ष आयुधन्यदाय कृतिं वसान आचर पिनाकं विप्रदागै विकिरद्रविलोहितनमस्ते यस्तु भगवः जास्ते सहस्रगुं हेतयो न्यमत्मन्यव पन्तुताः सहस्राणि सहस्रशो बाहुवो स्तवहेतयः तासामीशानो भगवः पराचीनामुखाकृति असङ्ख्याता सहस्राणि जैरुद्रा अधिभूम्यां ते कागं सहस्रयोजने वदनवानि तन्मसि वयगुं सोमव्रतेन वमनस्तनुविव्रतः प्रजावन्तः सचेमहि एकते रुद्रवागः तञ्जुगरुद्रा एकते रुद्रवाग आकुशै वसुः अवरुद्रिमदीमयवदेवं त्र्यम्बकं मायथानो वस्य संस्कर्यथानः श्रेयसंस्कर्यथानो व्यवसाययात् भेकजमसि भेकजङ्गवे स्वाय पुरुखाय भेकजं सुखं मेखाय मेखयै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामुतात एतते रुद्रा वसन्तेन परोमुजवतोतिः अवततधनवापि नाकावसः कृतिवासा अहिगुं सन्नः शिवोतिः त्रायुखं यमदग्नेः कश्यपस्य त्रायुखं जदेवे त्रायुखं तन्नो वतु त्रायुखं शिवो नामासि स्वदितस्ते पिता नमस्ते अस्तु मामाहिगुंसेः निवर्तयाम्यायुकेनाद्याय प्रजना यराय पोखाय सुप्रजास्वाय सुवीर्याय इमा रुद्राय तव सैकप्रदिने क्षयद्वीराय प्रभरामहे मतिः यथा समसद्विपदे चतुपदे विश्वङ्कुष्ठं ग्रामे यस्मिन्ननातुरम् उग्रश्च भीमश्च ध्वान्तश्च धोनिश्च सा स्वाभियुग्वा विक्षिपः स्वाहा अग्निगुं हृदयेन सनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं यक्का सर्वन्नमन्तसनाभ्यामैशानमन्युना महादेवमन्तः परशुद्वैनुग्रं देवन् वसिष्ठुना वसिष्ठः नो सिंगिनिकोशाभ्याम उग्रं लोहितेन मित्रगुं सौरतेन रुद्रं दौरतेन दं प्रकीडेन मरुतो बलेन साजादं प्रबुध भवस्य कण्ठसरुद्रां सन्तः पार्श्वमहादेवस्य कच्छ वसिष्ठः पशुपतेः पुरी तत हरिः ॐ ॐ स्वः ॐ ॐ वाजश्चामि प्रसवश्चामि प्रयतिश्चामि प्रसिद्धिश्चामि धीतिश्चामि क्रतुश्चामि स्वरश्चामि श्लोकश्चामि श्रवश्चामि श्रुतिश्चामि ज्योतिश्चामि स्वच्छमे जगनेन कल्पन्तां प्राणश्चमे पानश्चमे ध्यानश्चमे शुचमे चित्तञ्चम आदितञ्चमे वाक्चमे मनश्चमे चक्षुश्चमे क्षोत्रञ्चमे दक्षश्चमे बलञ्चमे जगनेन कल्पन्ताम् ओजश्चमे सहश्चम आत्मा च मे तनुश्चमे शर्म च मे वर्म च मेऽङ्गानि च मे स्थेनि च मे परोमुखि च मे शरीराणि च म आयुश्च मे जरा च मे जगनेन कल्पन्ताम् ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्खिमा च मे द्रागिमा च मे ददं च मे वृद्धिश्च मे जगनेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महच्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिक्ष्यमाणं च मे सूक्तं च मे सुकृतं च मे जगनेन कल्पन्ताम् घृतं च मे लतं च मे यक्षमं च मे नामय च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे जगनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे गतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सुच मे प्रसूच मे क्षीरं च मे लयश्च मे जगनेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसेयश्च मे यश्च मे
जग्नेन कल्पन्ताम ऊर्च मे सुनता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुच मे शक्तिश्च मे सपीतिश्च मे क्रकिश्च मे वृष्टिश्च मे जैत्रञ्च म उद्भिद्यञ्च मे जग्नेन कल्पन्ताम रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुश्च मे प्रभुश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे क्षितञ्च मे नञ्च मे क्षुच्च मे जग्नेन कल्पन्ताम वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगच्च मे सुपथ्यञ्च मरिद्धञ्च मरिद्धिश्च मे क्लुप्तञ्च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे जग्नेन कल्पन्ताम वीरहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जग्नेन कल्पन्ताम अस्मा च मे नृत्तिका च मे गिरयश्च मे पर्वता च मे सिकता च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे शीशञ्च मे त्रपुश्च मे जग्नेन कल्पन्ताम अग्निश्च म आपश्च मे विरुधश्च म औषधयश्च मे कृष्टपच्याश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जग्नेन कल्पन्ताम वसुश्च मे वसतिश्च मे कर्मश्च मे शक्तिश्च मे तश्च म एमश्च म इत्याह च मे गतिश्च मे जग्नेन कल्पन्ताम अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जग्नेन कल्पन्ताम मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे पष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जग्नेन कल्पन्ताम पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जग्नेन कल्पन्ताम अगुसुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च मे उपागुसुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म अश्विनश्च मे प्रतिपस्थानश्च मे शुक्रश्च मे मंथे च मे जग्नेन कल्पन्ताम आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्रीवतश्च मे हार्योजनश्च मे जग्नेन कल्पन्ताम तृचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिकवणे च मे पूतभ्रश्च म आदवनीयश्च मे वेदिश्च मे बरहिश्च मे ब्रभतश्च मे मे ब्रभतश्च मे स्वगाकारश्च मे जग्नेन कल्पन्ताम अग्निश्च मे धर्मश्च मे कृश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्योश्च मे गुलयः सक्कर्यो दिशश्च मे जग्नेन कल्पन्ताम व्रतञ्च मऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्टिवे बृहत्रतन्तरे च मे जग्नेन कल्पन्ताम एका च मे त्रिशश्च मे त्रिशश्च मे पञ्च च मे सप्त च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशति च म एकविंशति च मे त्रयोविंशति च मे त्रयोविंशति च मे पञ्चविंशति च मे पञ्चविंशति च मे सप्तविंशति च मे सप्तविंशति
सतिष्ठामि नववेगं सतिष्ठामि नववेगं सतिष्ठाम एकत्रिगं सच्चाम एकत्रिगं सच्चामि त्रयस्त्रिगं सच्चामि जगनेन कल्वन्ताम चतस्रश्चामि ष्टौचामि ष्टौचामि द्वादशचामि द्वादशचामि कूडशचामि कूडशचामि वेगं सतिष्ठामि वेगं सतिष्ठामि चतुर्वेगं सतिष्ठामि चतुर्वेगं सतिष्ठामि ष्टावेगं सतिष्ठामि ष्टावेगं सतिष्ठामि द्वात्रिगं सच्चामि द्वात्रिगं सच्चामि कत्रिगं सच्चामि कत्रिगं सच्चामि चत्वारिगं सच्चामि चत्वारिगं सच्चामि चतुश्चत्वारिगं सच्चामि चतुश्चत्वारिगं सच्चामि ष्टाचत्वारिगं सच्चामि जगनेन कल्वन्ताम त्रयवेचामि त्रयवेचामि द्वितीयवाचामि द्वितो हि चामि पञ्चाविश्चामि पञ्चाविचामि त्रिवतश्चामि त्रिवताश्चामि तुर्जवाचामि तुर्जो हि चामि जगनेन कल्पन्ताम पष्टवाचामि पष्टो हि चमक्षाचामि वसाचमरिकवचामि वेहचामि नड्वाचामि धेनुचामि जगनेन कल्पन्ताम वाजाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा हेन्मुग्धाय स्वाहा मुग्धाय वेनगोसेनाय स्वाहा वेनगोसेनान्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनसपतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा इयन्तेरान्मित्राय जन्ता सिजमन ऊर्जे त्वा वृष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्जग्नेन कल्पन्ताम् प्राणो जगनेन कल्पन्तां चक्षुर्जगनेन कल्पन्तां घुषोत्रं जगनेन कल्पन्तां वाग्जगनेन कल्पन्तां मनो जगनेन कल्पन्तां आत्मा जगनेन कल्पन्तां ब्रह्मा जगनेन कल्पन्तां ज्योतिर्जगनेन कल्पन्तां घुष्वर्जगनेन कल्पन्तां पृष्ठं जगनेन कल्पन्तां जगनो जगनेन कल्पन्तां स्थूमश्च यजुचरिकच सामच बृहदरतन्तरञ्च स्वदेवा अगन्मामृता अभूम प्रजापतेः प्रजा भूम वेत्स्वाहा हरिः ॐ मारीचं वाचं प्रपदे मनो यजो प्रपदे साम प्राणं प्रपदे चक्षुश्रोत्रं प्रपदे वागोजः सहोजो मयि प्राणापानो यन्मे छिद्रं चक्षुः हृदयसमनसो वा तितृणं प्रकृतिर्मे दधातु सन्नो भवतु भुवनस्य पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्र आभुवदूति सदा व्रतः सखा कयाश्चिष्टया व्रतः कस्त्वा सत्यो मदानां गुस इष्टो मन्ददस दृढाचिदारुजै वसु अभिकोणः सखीनाम विताजरित्रणाम सतं भवास्त्यो वीहि कयास्त्वन्न ऊत्याभिप्रमन्दसे व्रकन्न कया तोत्रभ्य आवर इन्द्रो विश्वस्य राजते सन्नो अस्तु द्विपदे संजदुपदे सन्नो मित्रो संवरुण सन्नो भवर्त्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुरुक्रमः सन्नो वातः पवतालुसनस्तपतु सूर्यः सन्नः कनित्रदेवः पर्जन्यो अभिवर्कतु अहानिसंभवन्तु नः सगौरात्रैः प्रतिधीयतां सन्न इन्द्राग्नि भवतां वोभिः सन्न इन्द्रावरुणारातहव्यः सन्न इन्द्रापूकणा वातसात सोऽस्मिन्वा सोमासु विताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः स्योना पृथविनो भवानक्षरा निवेशने यचानः शर्मसप्रताः आपोष्टामयोस्तान ऊर्जे ददातन महेरणाय चक्षसे यो वः शिवतमो रसस्य भाजयते हनः उशतेरिव मातरः तस्मारं गमामगो यक्षसयाय च जिन्वत आपो च जनयता च नः योः शान्तिरन्तरिक्षगुं शान्तिः पृथ्वी शान्तिरापः शान्तिरौषधयः शान्ति वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधिधृतेन्द्रहुहमा मित्रस्य मा चक्षुका सर्वाणि भूतानि समीक्षन्ताम्
मित्रस्य चक्षुका सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुका समीक्षामहे द्रते द्रहुमाजौक्ते सन्दसि जीव्या संजौक्ते सन्दसि जीव्या सम्म नमस्ते हर्षे शौचिके नमस्ते अस्त्वरचिके अन्यां ते अस्मत्पन्तु हेतयः पावको असम्यग्ः शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयत्नवे नमस्ते भगवन् स्तूयतः स्वः समीहसे जतो जतः समीहसे ततो नो अभयं कुरु सन्नः कुरुप्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आपोकदयः सन्तु दुर्मित्रिया तस्मै सन्तु दूष्मान् द्वेष्टियन् वयन् दिक्मा तच्छुद्रे वहितं पुरस्तात् शुक्रमुच्चरतः पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतं मदिनाः स्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इंद्रो वृद्धसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओं पयः पृथिव्यां पय ओखदिखु पयो दिव्यन्तरिक्षे पयोदाः पयस्वती प्रदिशः सन्तु मह्यम् ओं विष्णोरराटमसि विष्णोः संप्रतिष्ठो विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे ओं अग्निर्देवता तो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओं चत्वारि शृंगा त्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासु अस्य त्रिधा वधू रकभो रवीति महो देवो मृत्या आविवेश ओं नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम अदितिर्जौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पंचजना अदितिर्जातमदितिर्जनित्वं दीर्घायुत्वाय बलाय वर्चसे सुप्रजास्त्वाया च सा अथो जीव शरदः शतं द्योः शान्तिरन्तरिक्षगुं शान्ति पृथ्वी शान्तिरापः शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्ति सर्वगुं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि ओं आकृष्णेन रजसा वर्तमानो निवेशयन्न व्रतं व्रत्यञ्च हिरण्मयेन सविता रथेन देवो याति भुवनानि पशयन्न ओं सूर्याय नमः ओं इमं देवा असपत्नगुं सुवध्वं महते क्षत्राय महते ज्येष्ठ्याय महते जानराजायेन्द्रसे द्वियाय इमम मुख्यपुत्रममुखे पुत्रमसे विस एकवोमि राजा सोमोऽस्माकं ब्राह्मणानागुराजा ओं चन्द्राय नमः ओं अग्निर्मूर्ध्वा दिवः कपतिः पृथिव्या अयम् अपागुरेतागुषि जिन्वति ओं भूमाय नमः ओं उद्बुध्नस्वाग्ने प्रतिजाग्रहित्वमिष्टापूर्ते सगुं जेठामयञ्च अस्मिन् सदस्ते अद्युतरस्मिन् विश्वे देवा यजमानश्च सीदत ओं बुधाय नमः ओं बृहस्पति अतिजदर्जो अर्माद्युं दिभाति ऋतुमञ्जने कुजदिदयज वसरित प्रजात दस्मासु सुदृढं देहि चित्रं ओं बृहस्पते नमः ओं अन्नात् परिश्रुतोरसंब्रह्मणा व्यपिबत छत्रं पयः सोमं प्रजापतिः ऋतेन सत्यमिन्द्रयं विपानगुशुक्रमन्दसः इन्द्रसे ह्यमिदं पयोमृतं मधु ओं शुक्राय नमः ओं सन्नो देवी रविषय आपो भवन्तु पीतये संजोरविस्रवन्तु नः ओं शनिश्चराय नमः ओं काण्डात् प्ररोहं ते परुकः परुस्परि एवानु दूर्वे प्रतनुसहस्रेण शतेन च ओं राहवे नमः ओं केतुं प्रणवन्न केतवे पेथो मर्या अपेशसे तमुकद्भिरजायताः ओं केतवे नमः ओं अग्निर्जनित्रमसि विष्णु च उर्वश्यायुरसि पुरुरवा असि गायत्रेण त्वा छन्दसा मन्थामि जागतेन त्वा छन्दसा मन्थामि त्रेष्टुवेन त्वा छन्दसा मन्थामि ओं मुन्थाय नमः
ॐ हरिः ॐ मा ईके तो वेत्वायवस्थदेवो वः सवेता प्रार्पयतु श्रेष्ठतमा यकरेमण काप्यावत्वमज्ञा इन्द्राय भागम् प्रजावतीरनमीव अयक्षमावस्तेन ईशतमादसभ्रुं सुप्लध्रुवा अस्मिन् गोपरुचाद्बहवीर्यजमानस्य पशुन्न पाहि ॐ वसुः पवित्रं मा ॐ हिरण्मयेन पात्रेण सत्यशापिहितं मुखं दोषावादिते पुरुकः शोषावहं मा ॐ खं ब्रह्मा ॐ खं ब्रह्मेति कर्म ब्रह्मा ॐ यजुर्वेदाय नमः ॐ अग्ने ॐ अग्निं मीळे पुरोहितं यज्ञस्य देवमृद्विजं ओंकारं रत्नदातमं ॐ ऋग्वेदाय नमः ॐ अग्नाय हिविधये ग्रहाणो हव्यदाते निहोता सत्सिमरेति ॐ सामवेदाय नमः ॐ सन्नो देवी रविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः ॐ अथर्वणवेदाय नमः ॐ सर्वे खम एक वेदान गुरथो इत्थान सर्वे खम वेद वेदान गुरथेन विचिंचति ॐ शांति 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 सुख शांतिर्भवतु सर्वारिष्ट सुख शांतिर्भवतु मम यजमान गृहे सुख शांतिर्भवतु ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमो भवे भवे नाति भवे भवस्मां भवद्भवाय नमो वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो शूद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रंथाय नमः सर्वभूतदमनाय नमो मनोधनाय नमो ॐ अघोरेभ्यो अथ घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रा प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मण शिवो मे अस्तु सदा शिवो मा ॐ शिवो नामासि स्वदितिष्ठै स्मिता नमस्ते स्तु माहि वंशैः निवटयाम्यायुकेनादयताय प्रजनाय राय पोकाय सुप्रजात्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुभयत्तद्रन्तन्न आशुभ ॐ द्यौ शान्तिरन्तरिक्षगुं शान्तिः पृथ्वी शान्तिराप शान्तिरौषधय शान्ति वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगुं शान्ति शान्तिरेव शान्ति श्यामा शान्तिरेधि अनेन कृतेन रुद्राभिषेक मम यजमान संकल्पितकार्य सिद्ध्यर्थे महादेवाय अर्पणमस्तु। ॐ नमः संभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च।